ब्रह्मविचारसार परमाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ओम शांति शांति शांति। भूत अर्थे विद्यमानात् धातोः निष्ठा प्रत्ययः स्यात्। अनेन सूत्रेण क्त प्रत्ययस्य क्तवतु प्रत्ययस्य च विधानं कृतम्। क्त प्रत्ययोऽपि भूतार्थे भवति, क्तवतु प्रत्ययः अपि भूतार्थे भवति, किन्तु उभयोः प्रत्यययोः भेदः वर्तते। क्त प्रत्ययः भाववाच्ये कर्मवाच्ये च भवति, क्तवतु प्रत्ययश्च कर्तृवाच्ये भवति। यः धातु अकर्मकः वर्तते तस्मात् क्त प्रत्ययः भाववाच्ये भवति। यः धातु सकर्मकः वर्तते तस्मात् धातोः क्त प्रत्ययः कर्मवाच्ये भवति। अत्र द्वित्राणि उदाहरणानि दत्तानि। स्नातं मया, अहम् अस्नाशिषम्, अहम् अस्नाम् इति कर्तृवाच्ये तिङन्ते प्रयोगे सति वाक्यं भवति। क्त प्रत्यये कृते सति स्नातं मया, मया स्नातम्। यदि कर्मणः विवक्षा न भवेत् तत्रापि एतादृशाः एव प्रयोगाः भवन्ति। मया दृष्टं, मया घटः दृष्टः, मया चित्रं दृष्टम्, अहं बालकं दृष्टवान्, अहं गीतं श्रुतवान्, मया गीतं श्रुतम्। बालकः गृहं गतः, बालकः गृहं गतवान्, किन्तु अत्र भवति गतः इति अपि भवति कर्तृवाच्ये। सः भिन्नः इदानीं विषये भविष्यति। कुत्रचित् क्त प्रत्ययो अपि कर्तृवाच्ये भवति। केभ्यश्चित् धातुभ्यः क्त प्रत्ययोऽपि कर्तृवाच्ये भवति। तत्र सूत्रमेव वर्तते तद् गत्यर्था कर्मक श्लिश शीङ् स्थास वस जन रुह जीर्यतिभ्यश्च इति केचन धातवः वर्तन्ते। गत्यर्थकाः धातवः, अकर्मकधातवः, तेभ्यः कर्तृवाच्ये अपि क्त प्रत्ययः भवति। अतः अस्य उदाहरणानि भवद्भिः लेखनीयानि। भवन्तः लिखन्तु उदाहरणानि। मया संस्कृतं पठितम्, मया विष्णुः ध्यातः, अहं विष्णुं ध्यातवान्, मया विष्णुः ध्यातः। मया पुस्तकं क्रीतं, मया पुस्तकं क्रीतम्, अहं पुस्तकं क्रीतवान्। मया कदापि कस्यापि धनं न चोरितं, न चोरितम्, अहं न कस्यापि धनं चोरितवान् इति अनेन प्रकारेण बहूनि उदाहरणानि लिखन्तु भवन्तः। अन्यथा केवलं सूत्रद्वयं पठनेन सर्वम् अभवत् इति तु न। क्त प्रत्यये कुत्र कुत्र भवति, कथं कथं तस्य रूपाणि भवन्ति, तत्र अहिमिव्याख्यायां बहूनि उदाहरणानि सन्ति अस्य। कस्य धातोः निष्ठा प्रत्यये किं रूपम् इति तत्र लिखितमस्ति। अतः तुमुन् प्रत्ययान्तस्य, अनियर् प्रत्ययान्तस्य वा पुनः अत्र निष्ठा प्रत्ययान्तस्य महत्त्वपूर्णानि यानि उदाहरणानि सन्ति, बहुवारं येषां प्रयोगः भवति, तेषाम् अधिकविचारः अस्माभिः कर्तव्यः। अन्यथा किं ग्रहणे वा कण्ठस्थीकरणे कृतप्रकरणं कठिनं नास्ति,
तत्र लम्बायमाना वृत्तिः अपि न वर्तते। तथा च सूत्राणाम् अर्थावबोधः अपि कठिनः नास्ति, किन्तु तत्र तेषां प्रत्ययानाम् उदाहरणानि यदि वयं बहूनि पश्यामः चेत् अस्माकम् अधिकः लाभः भवति, अन्यथा किं समाप्तं कृदन्तप्रकरणम्। अतः भवन्तः यः कोऽपि विशिष्टः प्रत्ययः आगच्छति, यथा अत्र अयं प्रत्ययः वर्तते निष्ठा, पूर्वं गत अणुल प्रत्ययः, त्रिच प्रत्ययः, तेषां कथं प्रयोगाः भवन्ति वाक्येषु तदापि अस्माकं ज्ञानम् अपेक्षितं न वा? एतेषां प्रत्ययानां कथं प्रयोगः क्रियते? केवलं श्रुत्वा पुस्तकसमाप्तिः ग्रन्थसमाप्तिः एतत् प्रयोजनमस्ति वा अस्माकं पठनस्य? वयं व्यवहारे अपि अस्य प्रयोगं कथं कर्तुं शक्नुमः? अस्तु, वयं न कर्तुं शक्नुमः, किन्तु यत्र वर्तते संस्कृतसाहित्ये तादृशाः प्रयोगाः, तेषाम् अर्थान् बोद्धुं ज्ञातुं वयं समर्थाः भवामः इति अस्माकं लक्ष्यमस्ति न वा? किमर्थं पठामः? केवलं ग्रन्थसमाप्त्यर्थं न पठामः, अपि तु संस्कृतसाहित्ये अस्माकं गतिर्भवेत्। वयं श्लोकं दृष्ट्वा तस्य अर्थं ज्ञातुं सक्षमाः भवामः। यदि बहु कठिनता वर्तते तत्र तु सर्वेषां कृते विचारः कर्तव्यः एव भवति, किन्तु सामान्यरूपेण गीतायाः श्लोकाः सन्ति, यथा तत्र सरलप्रयोगाः वर्तन्ते। तत्र कः सः धातुः, किं तत्र रूपं वर्तते, यथा किं वर्तते निहत्य, निहत्य अत्र कः धातुः, कश्च प्रत्ययः, का प्रीतिः स्यात् जनार्दन, निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन, पापमेवाश्रयेदस्मान् हत्वै ताना ततायिनः, हत्वा एतान् आततायिनः। तत्र तत्र कीदृशाः प्रयोगाः भवन्ति, तस्य यदि विचारं वयं न कुर्मः, निष्ठाप्रत्ययान्तस्य प्रयोगः गीतायां कुत्र जातः तस्य प्रयोगः द्रष्टव्यः। तथा कृपयाविष्ट आविष्ट निष्ठाप्रत्ययान्तः प्रयोगः वर्तते इति भवन्तः अधिकं चिन्तयन्तु अस्मिन् विषये। सूत्राणां कण्ठस्थीकरणं चिन्तनं न भवति, तत् कण्ठस्थीकरणाय कियान् समयः अपेक्षितः भवति? 10-15 निमेषेषु सूत्राणि कण्ठस्थी भवन्ति, किन्तु इदानीं भवतां वयः आयुः कण्ठस्थीकरणेन सन्तुष्टिः भवेत्, तादृशी आयुर्न वर्तते, तदायुः नास्ति इदानीम्। अर्थावबोधः भवेत्, अन्यथा अस्मिन् निरसता आगमिष्यति। किं वयं पठामः किन्तु न कोऽपि लाभः दृश्यते, लाभः न दृश्यते, तस्य कारणं भवन्तः एव न वा? अधिकं चिन्तनीयं तत्र तत्र। उदाहरणानि पश्यन्तु, एकस्य प्रत्ययस्य 10 उदाहरणानि लिखन्तु, तदा किं भवेत्? अस्माकं यत्र कुत्र कश्चन प्रयोगः आगच्छति, शीघ्रम् अस्माकं बुद्धिर्गच्छेत्, अयं धातु अयं प्रत्ययः अनेन प्रकारेण एतद्रूपं निष्पन्नम् इति। गीतायामेव अस्माभिः संस्कृतम् अस्माभिः यत् पठितं तस्य परीक्षणं कर्तव्यम्। अहं ज्ञातुं शक्नोमि वा ये प्रयोगाः तत्र भवन्ति गीतायां? समासाः वर्तन्ते, कुत्रचित् तिङन्तप्रयोगाः सन्ति, कस्यापि लकारस्य तिङन्तप्रयोगः, कृदन्तरूपं वर्तते, तद्धितान्तरूपं वर्तते, तेषां परीक्षणम् अस्माभिः तत्र कर्तव्यम्। धर्मस्य क्षेत्रं धर्मक्षेत्रं, तस्मिन् धर्मक्षेत्रे दृष्ट्वा तु पाण्डवानीकं, दृष्ट्वा अत्र कः प्रत्ययः इति विचारः तत्र कर्तव्यः। अस्तु, वयम् अग्रे चलामः। तप्रत्ययस्य विधायकं सूत्रमिदं निष्ठा, तवतु प्रत्ययस्य च विधायकं सूत्रम्। उभयोः प्रत्यययोः भेदं वयं दृष्टवन्तः। इदानीम् अग्रे इतो अत्रापि बहूनि उदाहरणानि तु सन्ति एव। श्रीहिंसायां धातुर्वर्तते, कः धातुः? श्रीहिंसायां, क्रियादिगणस्य धातुः। अस्मात् धातोः निष्ठा इति सूत्रेण क्त प्रत्यये कृते सति, निष्ठा इति सूत्रेण त प्रत्यये कृते सति श्री त इति स्थितिः। श्री त
अत्र किं भवेत्? आर्धधातुकस्येड् बलादेः सूत्रेण इडागमः स्यात्। धातु सेट् वर्तते, दीर्घरीकारान्तः धातुः, अतः अत्र इडागमः स्यात्। किन्तु अयं प्रत्ययः कित् वर्तते? एकाच श्री धातोः एकाच उगन्ताच्च धातोः कित् प्रत्ययस्य इडागमः न स्यात् इति सूत्रं पूर्वं गतं। स्वादिप्रकरणे, स्वादिगणप्रकरणे सूत्रं गतमासीत् एकं। श्रियुकः किति, श्रियुकः किति, श्रिय धातोः एकाच उगन्ताच्च धातोः। यह धातु एकाच वर्तते, उगन्तश्च वर्तते, उ रील् रि इति अन्ते वर्तते यस्य धातोः। तस्मात् धातोः गित् कितोः इट् न भवति। अयं प्रत्ययः कित् वर्तते, तथा च धातुः उगन्तः अस्ति, अस्ति न वा? रीकारान्तः इत्युक्ते उगन्तः धातुर्वर्तते। अस्माच्च धातोः कित् प्रत्ययस्य इडागमः न स्यात् इति इडागमस्य निषेधः अत्र कृतः श्रियुकः किति इति सूत्रेण। श्रियुकः किति इति सूत्रेण निषेधात् अत्र इडागमः न भवति। अस्तु, श्री त गुणोऽपि प्राप्तः, किन्तु गुणस्यापि निषेधः भवति किङ्गिति च सूत्रेण। किङ्गिति च सूत्रेण निषेधः। गुणस्य निषेधात् स्थितिः श्रीत इति वर्तते। तदनन्तरम् अत्र किं भवति? गुणः न भवति चेत् रीत इद् धातोः इति सूत्रेण दीर्घरीकारान्तस्य धातोः इकारादेशः भवति। रीत इत् धातोः इकारादेशः भवति। श्री रीकारस्य स्थाने इकारादेशे सति किं भवति? श्री शी भवति। तत्र ऋकारस्य स्थाने इकारे सति किं भवति? शी। किन्तु ऋकारस्य स्थाने विधीयमानः यः अण् सः रपरः सन्नेव प्रवर्तते, उरण् रपरः इति सूत्रेण अत्र रपरकः इकारादेशः भवति। शिर् इति जायते। किम् अभवत्? शिर्। अग्रे कः प्रत्ययः वर्तते? त प्रत्ययः। शिर् त। इदानीं सूत्रम् अग्रिमं प्रवर्तते। रेफात् परः अथवा दकारात् परः यः निष्ठा प्रत्ययस्य तकारः, निष्ठा प्रत्ययस्य यः तकारः, तस्य तकारस्य स्थाने नकारादेशः भवति। निष्ठा प्रत्ययस्य तकारस्य स्थाने एकः आदेशः नकारादेशः। कदा? रेफात् यदि परः वर्तते निष्ठा प्रत्ययः, यथा प्रकृतस्थले पश्यन्तु न, पश्यतु। शिर् त, शिर् त, अयं निष्ठा त प्रत्ययः रेफात् परः अस्ति न वा? रेफात् परः यः निष्ठा तकारः अथवा दकारात् परः यः निष्ठा प्रत्ययः, तस्य निष्ठा प्रत्ययस्य स्थाने नकार आदेशः स्यात्। तस्य निष्ठा प्रत्ययस्य स्थाने न आदेशः भवति। शिर् त तस्य स्थाने न भवति नकारादेशः। तस्य नकारादेशस्य विधानाय सूत्रमिदं वर्तते। तथा च यदि दकारात् परः निष्ठा प्रत्ययः वर्तते, दकारात् परः निष्ठा प्रत्ययः, यथा भिद् धातोः क्त प्रत्यये विहिते सति भिद् त इति स्थितिः। भिद् त। अत्र किं भवति? दकारात् परः निष्ठा प्रत्ययः। अत्रापि निष्ठा प्रत्ययस्य तकारस्य स्थाने नकारादेशः भवति। नकारादेशे सति किं भवति? भिद् न, भिद् न। केवलं निष्ठा प्रत्ययस्य तकारस्य स्थाने एव नकारादेशः भवति न इति तु न, अपि तु दकारस्य स्थाने अपि नकारादेशः भवति। दकारात् परः यदा निष्ठा प्रत्ययः आगच्छति तदा निष्ठा प्रत्ययस्य यः अवयवः तकारः तस्यापि स्थाने नकारादेशः भवति, पूर्वस्य दकारस्य स्थाने अपि नकारादेशः भवति। उभयोः स्थाने नकारादेशः भवति। भिन्न इति रूपं। भिद् दकारस्य स्थाने अपि नकारः,
निष्ठात प्रत्ययस्य तकारस्य स्थाने अपि नकार नकार भिन्न इति रूपं छिन्न भिन्न छिन्न क्लिन्न इति रूपाणि भवन्ति। रेफात् परः वर्तते निष्ठा प्रत्ययः चेत् केवलं निष्ठा प्रत्ययस्य तकारस्य स्थाने एव नकारः भवति, रेफस्य स्थाने नकारः न भवति। किन्तु दकारात् परे वर्तते चेत् उभयोः स्थाने नकारादेशः भवति। पश्यतु इदानीं नकारादेशविधानाय स्थितिः अस्माकं कीदृशी आसीत्? उदाहरणे शिर् त इति स्थितिः। पूर्वम् एतदपि सूत्रं योजयन्तु। शिर् त, अत्र किं वर्तते? शिर् अयं धातुः अस्ति न वा? अस्ति। अयं धातुः कीदृश वर्तते? रेफान्त धातुः इदानीम् अभवत्। अयं रेफान्त धातुः वकारान्त धातुः उपधाया इकः दीर्घः स्यात् हलि हलि च इति सूत्रं। रेफवान्तस्य धातोरुपधाया इकः दीर्घः स्यात् हलि इति एकं सूत्रं वर्तते। अनेन सूत्रेण किं भवति? शिर् इति रेफान्त धातोः उपधाया इकः दीर्घः भवति। दीर्घे सति शीर्, अग्रे वर्तते त, शीर् त। इदानीं निष्ठात प्रत्ययस्य तकारस्य स्थाने नकारादेशविधानाय सूत्रम् अग्रिमं प्रवर्तते। सूत्रं वर्तते रदाभ्यां निष्ठातो नः पूर्वस्य च दः। रदाभ्यां निष्ठातो नः पूर्वस्य च दः। रदाभ्यां पंचमी विभक्ते द्विवचनं, निष्ठातः षष्ठी विभक्तेः एकवचनं, नः प्रथमा विभक्ते एकवचनं, पूर्वस्य षष्ठी विभक्ते एकवचनं, च इति अव्ययं, दः इति षष्ठी विभक्ते एकवचनं। रदाभ्यां निष्ठातः नः रेफ रश्च दश्च रदौ ताभ्यां रदाभ्यां रेफात् परः दकारात् परः यह निष्ठातः, यह निष्ठा प्रत्ययस्य तकारः। निष्ठातः, निष्ठातः इत्युक्ते निष्ठा प्रत्ययस्य तकारः, तस्य निष्ठा तकारस्य स्थाने नः स्यात्। कः आदेशः स्यात्? न आदेशः स्यात्। रेफात् परः दकारात् परः यः निष्ठा प्रत्ययस्य अवयवभूतः तकारः, तस्य स्थाने नकार आदेशः स्यात्। ज्ञातं? तथा च पूर्वस्य च दः। पूर्वस्य इत्युक्ते प्रत्यय अपेक्षया पूर्वः कः विद्यमानः वर्तते? धातुः वर्तते। तो पूर्वस्य धातोः दकारस्य निष्ठा प्रत्ययापेक्षया पूर्वं विद्यमानः यः धातोः दकारः, तस्य दकारस्य स्थाने अपि नकारादेशः स्यात्। पूर्वस्य च दः, पूर्वस्य दकारस्य स्थाने अपि नकारः। निष्ठा त प्रत्ययस्य स्थाने अपि नकारः, तथा च धातोः यः अन्तिम दकारः वर्तते तस्यापि स्थाने नकार आदेशः स्यात् इति सूत्रेण विधीयते। एतत् कार्यं विदधाति सूत्रमिदं। टीकायां पश्यन्तु। रदाभ्यां परस्य निष्ठा तस्य नः स्यात्। रेफात् दकारात् परः यः निष्ठा तकारः, तस्य निष्ठा तकारस्य स्थाने नः नकारादेशः स्यात्। निष्ठा प्रत्ययस्य स्थाने केवलं नकारः इति न, अपितु निष्ठा अपेक्षया पूर्वस्य धातुर्दस्य च। निष्ठा प्रत्यय अपेक्षया पूर्वं विद्यमानः यः धातुः, तस्य धातोः यः दकारः, तस्य दकारस्य स्थाने अपि न आदेशः स्यात्। तर्हि उदाहरणं वयं विचारयन्तः स्मः यत् श्रीहिंसायाम् इत्यस्मात् धातोः निष्ठा प्रत्यये कृते सति श्रीत इति स्थितौ इडागमस्य श्रीयुकः किति इति सूत्रेण निषेधः भवति। इडागमः न भवति, गुणस्य अपि निषेधः भवति। स्थितिः वर्तते श्रीत। तदनन्तरं किं सूत्रं प्रयुक्तम् अस्माभिः? श्रीत। अत्र तदाभ्यां निष्ठातो नः पूर्वस्य च दः।
रेफ न वर्तते अत्र श्री इत्यत्र रेफ अस्ति वा श्रीत रीतैत् धातोः तत्र लिखितमस्ति रे। संक्षेपतः रीतैत् धातोः रीतैत् धातोः इति सूत्रेण किं भवति दीर्घरीकारस्य स्थाने इकारादेशः भवति स च इकारादेशः रपरः स इकारादेशः कीदृशः भवति रपरः रपरकः भवति रेफः परे वर्तते यस्य तादृशः भवति इकारादेशः तर्हि इकारादेशे सति भवति शिर् शिर् अग्रे वर्तते त शिर् त इदानीं प्रकृतेन सूत्रेण रेफात् परस्य निष्ठा त प्रत्ययस्य स्थाने त प्रत्ययस्य तकारस्य स्थाने नकारादेशः भवति नकार आदेशे सति का स्थितिर्वर्तते का स्थितिर्भवति शीर् न इति स्थितिः शीर् न स न दन्त्यः वर्तते तकारस्य स्थाने विधीयमानः यः नकारः स दन्त्यः वर्तते शीर् न अत्र कीदृशनकारः लिखितः वर्तते दन्त्यनकारः लिखितः मूर्धन्यनकारः वा मूर्धन्यनकारः कुत्र पश्यति भवान् मूर्धन्यनकारः अत्र लिखितः शीर्ण अत्र कः नकारः लिखितः मूर्धन्यनकारः दन्त्यनकारस्य स्थाने मूर्धन्यनकारकेन सूत्रेण अनेन सूत्रेण समानपदे रसाभ्यां नोणः समानपदे इति सूत्रेण णत्वं भवति दन्त्यनकारस्य स्थाने णकार आदेशो भवति रूपं सिद्ध्यति शीर्णः शीर्णः इत्युक्ते यः नष्टः जातः स भवति शीर्णः हिंसितः यस्य हिंसा जाता यस्य हिंसां कृतवान् कश्चन स भवति शीर्णः जीर्णः इति न भवति वा जीर्णः ज्रि वयो हानौ धातोः निष्ठा प्रत्यये कृते सति भवति जीर्णः इति प्री धातुः भवति पूर्णः क्री कीर्णः पूर्णः ॐ पूर्णमिदं ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्ण तत्र प्रीपालनपूर्णयोः इति धातोः निष्ठाक्ता प्रत्ययः ऊकार तत्र ऊकालो किं तत्र वर्तते रीतै धातोः अपवादभूतं सूत्रं तत्र वर्तते उदोष्ठपूर्वस्य ओष्ठवर्णः यदि पूर्वं वर्तते चेत् दीर्घरीकारस्य स्थाने उकारादेशः भवति जुहोत्यादिगणे सूत्रं गतम् इदम् उदोष्ठपूर्वस्य प्री धातोः विचारसमये तेन सूत्रेण उकारः भवति पूर्णः उदोष्ठपूर्वस्य सूत्रं जुहोत्यादिगणे द्रष्टव्यम् उदोष्ठ्यपूर्वस्य पूर्णः इति रूपसाधनाय अत्र नास्ति तस्य आवश्यकता शीर्णः जीर्णः कीर्णः अत्र नास्ति आवश्यकता इदानीं दकारान्तस्य उदाहरणं दीयते भिद धातोः निष्ठा प्रत्यये कृते सति भिद त इति स्थितिः भिद धातुः अकर्मक अनिट् वर्तते दान्तेषु अद शुद खिद छिद तुद नुद पद्य भिद धातु अनिट् वर्तते अतः इडागमो न भवति भिद त पुगन्तलघुपदस्य च सूत्रेण गुणोऽपि न भवति प्रत्ययः कित् वर्तते अतः भिद त तर्हि किं सूत्रं प्रवर्तते अस्यां स्थितौ भिद त रदाभ्यां निष्ठासु नः पूर्वस्य च दः अनेन सूत्रेण किं भवति दकारस्य स्थाने निष्ठा प्रत्ययस्य यः तकारः तस्य स्थाने नकारः भवति इत्युक्ते प्रत्ययः भवति न प्रत्ययः भवति न त प्रत्ययः आसीत् इदानीं भवति न तथा च किं कार्यं करोति सूत्रमिदं दकारस्य अपि स्थाने दकारस्य अपि स्थाने नकार आदेशं विदधाति धातोः दकारस्य स्थाने अपि नकारः भवति दकारस्य स्थाने नकारे सति भिन् अग्रे वर्तते न भिन्ना सुप्रत्यये कृते सति भिन्नः
अनेनैव प्रकारेण छिद धातुः छिन्नः इति रूपं भवति। भिन्नः छिन्नः। खिन्नः भिन्नः इत्युक्ते अस्य भेदनं कृतं। अलग मया काष्ठं भिन्नं भिन्नम् इत्युक्ते अहं काष्ठं विदारितवान्। छिन्नम् अहं काष्ठस्य भागद्वयं कृतवान् इति। छिन्नं भिन्नम् इति तावत् भेदः न वर्तते। विदारणं विदारणम् इत्युक्ते भवति फाडना। अहं काष्ठं विधाता भिनद्मि, अहं काष्ठं छिनद्मि इति। तत्र अर्थः इत्युक्ते छिनद्मि इत्यस्य अर्थः भवति, भेदिका अस्य अर्थः भवति अहं भागद्वयं करोमि। द्वैधीकरणं, भागद्वयकरणं। काष्ठं वर्तते, अहं कुठारेण किं करोमि? द्वैधीभावं करोमि, तस्य भागद्वयं विभागद्वयं करोमि। छेदनं छेदनं भेदनं। भेदनम् एतदपि भवति। भेदनम् इत्युक्ते किं वर्तते? अस्याः भित्तिकायाः भेदनं। भेदनम् इत्युक्ते केवलं तत्र छिद्रकरणं, तस्य त्रोटनं न भवति सर्वथा। छिद्रकरणं छिद्रकरणेनापि भेदनं भवति, किन्तु छेदनम् इत्युक्ते भवति भागद्वयकरणम् एव छेदनं। भेदनं यथा न किं करोतु, एतद् लक्ष्यस्य भेदनं करोतु। लक्ष्यभेद, लक्ष्यभेद। भेद इत्युक्ते तत्र स्पर्शः स्यात् अस्माकं, तद्भेदनं भवति। वस्तुदृष्ट्या भेदनं शब्दस्य अर्थः विदारणं। द्रि हिंसायामेव वर्तते। तस्य उदरादेः किं वर्तते? त्रोटनम्। उदरस्य विदारणम्। अस्य कृते अपरः शब्दः न स्मर्यते इदानीं। फाडना इति वयं वदामः हिन्दीभाषायां। तस्य त्रोटनं तु केवलं तोडना इति भवति अर्थः अस्य त्रोटनं। विदारणं, भेदनं, छेदनं, कर्तनम् इति एव वर्तते। तस्य कर्तनम्, उदरस्य कर्तनम् एव भवति भेदनं। शल्यक्रियायां यथा भवति। अस्तु, अर्थं बुद्धवन्तः भवन्तः ज्ञातवन्तः। अहं किं वदामि? बुद्धशब्दः अपि निष्ठाप्रत्ययान्तः वर्तते। भवन्तः बुद्धवन्तः, वारं वारं प्रयोगाः भवन्ति। क्तप्रत्ययस्य क्तवतु प्रत्ययान्तस्य प्रयोगाः भवन्ति। भवन्तः ध्यानं न यच्छन्ति चेत् कथं तत्र यथा अपेक्षित तथा बोधः कथं भवेत्? अनुमानेन कथं ईषद् भवेत् भवतां बुद्धौ, किन्तु ततोपि किं तत्र विश्वासपूर्वकः यः बोधः स न भविष्यति यदि प्रत्ययानाम् उपरि यावत् अपेक्षितं तावत् ध्यानं न भवेत् चेत्। इदानीम् अग्रे सरलाः एव विषयाः सन्ति। केवलं निष्ठात प्रत्ययस्य स्थाने नकार आदेशविधानाय एव द्वित्राणि सूत्राणि सन्ति। यथा वयम् अनेन सूत्रेण रदाभ्यां निष्ठातो नः सूत्रेण निष्ठात प्रत्ययस्य स्थाने नकार आदेशं कृतवन्तः, तथैव अग्रे अपि न आदेशकरणाय सूत्रं प्रवर्तते। संयोगादेरातो धातोर्यण्वतः। संयोगादेरातो धातोर्यण्वतः। संयोगादेः पंचमी विभक्ति एकवचनम्। आतः पंचमी विभक्तेः धातोः पंचमी विभक्ति एकवचनम्। यण्वतः पंचमी विभक्ति एकवचनम्। यण् अस्य अस्मिन् वा अस्ति इति यण्वान्। यण् यवरल इति चतुर्षु वर्णेषु कश्चन वर्णः यस्मिन् धातौ वर्तते सः धातु यण्वान्। सः धातु यण्वान्। यथा किं भवति? गुणवान्, धनवान् इति भवति न वा? तथा यण्वान् न नपुंसकं नास्ति। यण्वान्, यण्वन्तौ, यण्वन्तः, यण्वन्तं, यण्वन्तौ, यण्वतः पंचमी विभक्ति एकवचनं। यण्वतः धातुः। यः धातु संयोगादि वर्तते। धातोः विशेषणत्रयम् अस्ति अत्र। कति विशेषणानि सन्ति धातोः? त्रीणि विशेषणानि। प्रथमं विशेषणं संयोगादिः। धातु कीदृशः भवेत्? संयोगादिः। संयोगः आदिः यस्य आदौ आरम्भे संयोगः वर्तते तादृशः धातुः। तथा च आतः
आकारान्तः धातुः कीदृश धातुः अपेक्षितः आकार आकारान्तः धातुः तृतीयं विशेषणं यणवान् यः धातुः यणवान् यवरल इति एतेषु अन्तस्थसंज्ञकेषु वर्णेषु अन्यतमः वर्णः यस्मिन् धातौ वर्तते तादृश धातुः चतुर्षु वर्णेषु अन्यतमः यः कश्चन वर्णः तेन युक्तः यः धातुः एतेभ्यः त्रिभ्यः विशेषणेभ्यः युक्तः एतैः त्रिभिः विशेषणैः युक्तः यः धातुः तस्मात् धातोः विहितः यः निष्ठा त प्रत्ययः तस्य स्थाने नकार आदेशः स्यात् निष्ठा तस्य नः स्यात् एतस्मात् धातोः विहितः यः निष्ठा प्रत्ययः तस्य निष्ठा प्रत्ययस्य त प्रत्यय तकारस्य स्थाने नकार आदेशः स्यात् उदाहरणं द्रा कुत्सायां गतो द्रा धातुर्वर्तते एकः द्रा धातोः आदौ संयोगः वर्तते दकारस्य रेफस्य च संयोगः संयोगादि अयं धातुः आकारान्तः वर्तते धातु अयं आकारान्तोऽपि वर्तते यणवान् वर्तते धातौ यण् वर्तते रेफः वर्तते तत्र यणवान् वर्तते त्रिभिः विशेषणैः अयं युक्तः वर्तते धातुः अतः अस्मात् धातोः यः निष्ठा प्रत्ययः भवति तस्य निष्ठा प्रत्ययस्य यः तकारः तस्य स्थाने नकार आदेशः भवति द्रात इति स्थितिः किन्तु इदानीं भवति द्राण पुनः आट्कुपाङ्गं व्यवायेपि सूत्रेण प्रत्ययस्य नकारस्य स्थाने मूर्धन्यणकारे सति द्राणः किं रूपं भवति द्राणः द्राणः इत्युक्ते किं भवति यः कुत्सिततया गतवान् कुत्सितता इत्युक्ते यः मद्यपः वर्तते मदिरापानं करोति सः कथं गच्छति कथं चलति सः अनेन प्रकारेण चलति न वा इतस्ततः अस्मात् तटात् तस्मिन् तटे तस्मात् तटात् अस्मिन् तटे गच्छति आगच्छति तादृशी या गतिः घ्रा तदपि अस्ति घ्राणः घ्रा गन्धोपादाने धातुः निष्ठा प्रत्यये सति भवति घ्राणः द्राणः म्लानः म्लै हर्षक्षये धातुः किं रूपं भवति म्लानः म्ला इति अपि धातुः आकारान्तः वर्तते संयोगादिर्वर्तते लकारेण लकारेण युक्तः वर्तते अतः अस्मात् विहितः यः निष्ठा प्रत्ययः तस्य तकारस्य स्थाने नकारादेशः भवति नकारादेशे सति म्लानः इति भवति म्लानः श्रापाके धातोः श्राणः इति रूपं भवति श्राणः अस्य अर्थः द्राणः सर्पः मद्यपः ग्रामं मद्यपेन ग्रामः द्राणः अथवा मद्यपः ग्रामं द्राणः द्राण इत्युक्ते गतवान् द्राणः शब्दस्य का अर्थः गतवान् किन्तु सरलतया न गतवान् कुत्सिततया गतवान् यः सर्पवत् यः गतवान् द्राणः शब्दस्य अर्थः गतवान् गतः गतः जानासि न वा अगच्छत् गमनं कृतवान् सः किन्तु सरलतया न अपि तु वक्रतया कुत्सिततया यः गतवान् द्राणः सर्पः वनं द्राणः द्राणवान् अत्र एतदपि विचारणीयं द्राणः द्राणः केवलं वयं त प्रत्ययस्य एव विचारं कुर्मः इति न अग्रे द्राणवत् तव तु प्रत्ययकृते सति किं भवति द्राणवत् प्रथमायाः एकवचने भवति द्राणवान् भिन्नवान् छिन्नवान् शीर्णवान् इति तव तु प्रत्ययान्तस्य रूपं केवलं त प्रत्ययान्तस्य विचारः नास्ति अग्रे वत् इति योजनया किं भवति तव तु प्रत्ययान्तं रूपं भवति द्राणवत् द्राणः द्राणवत् म्लानः म्लानवत्
श्राणः श्राणवत् श्राणवत्। यदा श्राणवत् भवति तदा तस्य रूपाणि द्राणवान् द्राणवन्तौ द्राणवन्तः द्राणवन्तं द्राणवन्तौ द्राणवतः गतवान् गतवन्तौ गतवन्तः गतवन्तं गतवन्तौ गतवतः। अनेन प्रकारेण रूपाणि भवन्ति। अग्रे ये ल्वादयः धातवः सन्ति, वादीनां ह्रस्वः एकं सूत्रं गतं दशगणप्रकरणे क्रियादिगणे। वादयः 24 धातवः, तेषां 24 धातूनां किं भवति? ह्रस्वः भवति। किं भवति तेषां? ह्रस्वः भवति, षित् प्रत्यये परे सति। इदानीं तेषु ऊ धातून् विहाय अन्ये ये धातवः तेभ्यः विहितः यः निष्ठा प्रत्ययः, तेभ्यः विहितः यः निष्ठा प्रत्ययः, तस्य स्थाने अपि नकार आदेशकरणाय सूत्रम् अग्रिमं प्रवर्तते। वादी तत्र 24 धातवः, किन्तु अत्र 21 धातवः एव उक्ताः सन्ति। 24 धातुषु धातुत्रयं विहाय प्रथमः धातुः वर्तते पू। पू धातोः विहितः यः निष्ठा प्रत्ययः, पू धातुः कृतः यः निष्ठा प्रत्ययः, तस्य स्थाने नकार आदेशो न भवति। पूतः किं रूपं भवति? पूतः इति रूपं कदाचन भवन्तः श्रुतवन्तः न वा? पूतं पवित्रम् इत्यर्थः भवति पुञ् पवने धातुः। तस्मात् धातुः निष्ठा त प्रत्ययस्य स्थाने न आदेशः न भवति। वादि 24 धातुषु पू धातुं विहाय, तथा च इतोपि धातुद्वयं तत्र वर्तते। ज्री इति अपि धातु, तत्र धातवः सन्ति पुञ् लुञ् स्त्रीं क्रीं व्रीं ध्वी श्री प्री इति तत्र परिगणिताः सन्ति धातवः, 24 धातवः। तन्मध्ये पू धातुं त्यजतु। पू धातुं त्यजतु। पू धातुं यदि वयं त्यजामः तदा तद्भवति ल्वादि। आरम्भः आसीत् पू धातुः, यदि पू धातुं वयम् अपसारयामः तर्हि ते धातवः भवन्ति ल्वादि। कीदृशः धातवः भवन्ति? ल्वादि। यथा युधिष्ठिरात् आरभ्य ये पाण्डवाः ते सन्ति युधिष्ठिरादि। युधिष्ठिरं गृहीत्वा ये पाण्डवाः ते पाण्डवाः युधिष्ठिरादि। यदि अर्जुनात् वयम् आरम्भं कुर्मः तदा किं भवति? अर्जुनादि। यदि वयम् अर्जुनादिः इति वदामः तर्हि भीमसेनस्य ग्रहणं न भवति, युधिष्ठिरस्य ग्रहणं न भवति। अर्जुनः आदिर्वर्तते येषां। द्वौ पाण्डवौ वर्तेते किन्तु वयं न वदामः, तयोः विषये वयं न वक्तुम् इच्छामः चेत् भवति अर्जुनादिः। ज्ञायते तत्? युधिष्ठिरादिः इति कथनेन पञ्चानां ग्रहणं भविष्यति, किन्तु अर्जुनादिः इति कथनेन त्रयाणाम् एव ग्रहणं भविष्यति। आरम्भः वयं कस्मात् कुर्मः एतस्य उपरि निर्भरं वर्तते। पू धातोः यदि आरम्भः तर्हि भवति प्वादि। ते धातवः कीदृशाः भवन्ति? प्वादि। यदि लू धातुतः आरम्भः चेत् ल्वादि। तेभ्यः ल्वादिभ्यः धातुभ्यः निष्ठात प्रत्ययस्य स्थाने नकार विधानाय सूत्रमिदं वर्तते ल्वादिभ्यः। ल्वादिभ्यः पंचमी विभक्तेः बहुवचनं। लू आदिर् येषां धातूनां ते धातवः ल्वादयः। तेभ्यः ल्वादिभ्यः। ल्वादयः कति धातवः? 21। तत्र तु 24 धातवः, किन्तु पू धातुं त्यजतु। तर्हि कति धातवः अवशिष्टाः? 24 धातुषु एकं यदि वयं त्यजामः तर्हि कति धातवः अवशिष्टाः तिष्ठन्ति? 23। तन्मध्ये अपि एकस्य धातोः वारद्वयं प्रयोगः कृतः वर्तते। एकस्य एव धातोः पाठभेदः वर्तते। ज्री
अयं धातु वर्तते तत्र ज्री धातो एव पाठभेदः वर्तते झ्री ध्री झ्री ध्री इति यदि वयं तं पाठभेदं त्यजामः झ्री ध्री इति धातुद्वयं यदि वयं त्यजामः तर्हि कति धातवः अवशिष्टाः तिष्ठन्ति? एकविंशतिः। कति धातवः? एकविंशतिः। अतः उच्यते एकविंशतिर्लुयादिभ्यः लुयादयः कति धातवः? एकविंशति संख्याकाः ये लुयादि धातवः तेभ्यः विहितः यः निष्ठा प्रत्ययः तस्य तस्य स्थाने अपि तस्य तकारस्य स्थाने अपि नकारादेशः स्यात् इति सूत्रेण विधीयते। ज्ञायते तत् सूत्रम्? उदाहरणं प्रथमः कः धातुर्वर्तते तत्र? लुञि छेदने धातुः। अस्मात् धातोः निष्ठा प्रत्यये कृते सति लू त इति स्थितिः, लू त इति स्थितिः। अत्रापि इडागमः तु प्राप्तः। ऊकारान्तः धातुर्वर्तते, सेट् अस्ति दीर्घ ऊकारान्तः, किन्तु इडागमस्य निषेधः भवति श्रीयुकः किति इति सूत्रेण। एकाच उगन्तः धातुः अयं, प्रत्यये वर्तते कित्, अतः अत्र इडागमः न भवति, गुणोऽपि न भवति, प्रत्ययः कित् वर्तते, किङिति च सूत्रेण निषेधः भवति। लूत इति स्थितिः, लूत। प्रकृतेन सूत्रेण निष्ठा त प्रत्ययस्य स्थाने न आदेशः भवति, नकारादेशे सति लून, सुप्रत्यये कृते सति लूनः, लूनः लूना इत्यपि भवति। पितुः यानम् अत्र आगतं लूना, स्त्रीत्वविवक्षायां लूना भवति, पुल्लिङ्गे तु भवति लूनः। मया सस्यं लूनम्, अहं मया शाकः लूनः, मया शाकः लूनः, मैंने सब्जी को काटा। अहं शाकं लूनवान्, अहं शाकं लूनवान्। मया शाटिका लूना, मया माला लूना, मया माला लूना। लूना न, लूना से अर्थ लेना न, काटना, काट दिया। छेदने, अहं छेदनं कृतवान्, अहं छेदनं कृतवान् इति। लूना, लूनापि किं करोति? श्रमस्य छेदनं करोति न वा? गमनागमनेन, पद्भ्यां गमनागमनेन यः श्रमः तस्य छेदनं करोति लूना, लूनः यानस्य नाम, अतः अहं वदामि अस्य पितुः क्रीतवान् अस्ति लूनः। जा धातुः वर्तते, जा वयो हानौ धातुः, तत्रैव ल्वादिषु अयमेकः धातुः वर्तते जा। जा धातोः निष्ठा त प्रत्यये कृते सति स्थितिर्वर्तते जात। का स्थितिः? जात इति स्थितौ अत्र जा धातोः सम्प्रसारण विधानाय सूत्रमेकं वर्तते। एतावदेव। ग्रही जा वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च इति सूत्रेण किति गिति प्रत्यये परे सति एतेषां नवानां धातूनां सम्प्रसारणं भवति। जा धातोः सम्प्रसारणे सति यकारस्य स्थाने इकारादेशः भवति। इज्ञनः सम्प्रसारणं, यणः स्थाने विधीयमानो यः इक्, यकारस्य स्थाने इकारः भवति। जा इत्यत्र यकारस्य स्थाने इकारे सति भवति जी, जी आ, जी आ। तदनन्तरम् आकारस्य स्थाने पूर्वरूपं भवति सम्प्रसारणाच्च इति सूत्रेण किं भवति? सम्प्रसारण इति सूत्रेण किं भवति? पूर्वरूपं भवति। सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपं। पूर्वरूपे सति का स्थितिः? जी, स्थितिः का वर्तते? जी। पूर्वं धातु आसीत् जा, इदानीम् अभवत् जी। जी अग्रे प्रत्ययः कः वर्तते? त प्रत्ययः वर्तते। जी
त ल्वादिभ्यः सूत्रेण निष्ठा त प्रत्ययस्य स्थाने न भवति न भवति जी न न इति स्थितिः जय इदानीं यः यत् सम्प्रसारणं वर्तते जय सम्प्रसारणं किम् अस्ति अत्र ई इ इकारः सम्प्रसारणं जय तस्य स्थाने दीर्घविधानाय सूत्रम् अग्रिमं प्रवर्तते दीर्घकरणाय सूत्रं प्रवर्तते हलः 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 पंचमी विभक्ति एकवचनम् अङ्गस्य अधिकारः वर्तते जय अङ्गावयवात् हलः अङ्गस्य अवयवभूतः यः हल् वर्णः वर्तते पश्यतु जी इति अङ्गं जय जी इति अङ्गम् अग्रे प्रत्ययः वर्तते त त अङ्गं किं जी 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 इति अङ्गं तत्र यत् सम्प्रसारणं वर्तते किम् इकार इकारः इकार। तस्मात् पूर्वं कः वर्णः जकारः जकारः। तस्मात् पूर्वं कः वर्णः जकारः। जकारः स अङ्गस्य अवयवः वर्तते वर्तते अङ्गस्य अवयवः अङ्गं किं जी जय जी इति अङ्गं तस्य अवयवः ज जकारः जय अङ्गावयवात् हलः अङ्गस्य अवयवभूतः यः हल् वर्णः जय जकारः तस्मात् जकारात् परं यत् सम्प्रसारणं जकारात् परं सम्प्रसारणं किम् इकार इकारः तदन्तस्य अङ्गस्य अवयवभूतः यः हल् वर्णः जकारः तस्मात् परं विद्यमानं यत् सम्प्रसारणम् इकारः जय तदन्तस्य तदन्ते वर्तते यस्य अङ्गस्य जय तदङ्गं किं जी जी इति अङ्गम् जी। अङ्गं किं वर्तते जी। जी तदन्तं किं जी जी इति अङ्गं जी। जी इति अङ्गस्य दीर्घः स्यात् जी इति अङ्गस्य दीर्घस्य जी इति अङ्गस्य इत्युक्ते दीर्घ जी इति अङ्गस्य यः अण् वर्तते जय अ इ उ वर्तते तस्य स स्थाने दीर्घ दीर्घः स्यात् इति सूत्रेण दीर्घः विधीयते अण् इत्यस्य अनुवर्तनं भवति अत्र ढ्रलोपे पूर्वस्य दीर्घ दीर्घोणः इति सूत्रात् अतः दीर्घ अङ्गावयवभूतः यः हल् वर्णः तस्मात् परं यत् सम्प्रसारणं तत् सम्प्रसारणम् अन्ते वर्तते यस्य अङ्गस्य तदङ्गं तस्य अङ्गस्य यो अण् तस्य दीर्घ दीर्घः स्यात् इति सूत्रेण सम्प्रसारणात्मकं यः सम्प्रसारणात्मकः यः इ वर्णः तस्य स्थाने दीर्घः भवति दीर्घे सति जीन सुप्रत्यये कृते सति जीनः जीनः इत्युक्ते जीर्णः जीर्णवयस्कः यस्य वयम् इदानीं समाप्तप्रायः वर्तते स भवति जीनः जीर्णः अस्य अर्थः मतलब जिसकी समानमेव वर्तते स वृद्धः जीनः इदानीं स जीनः वर्तते जीर्णः इदं पुस्तकं जीनं बहुत जीर्णम् अभवत् इयं जङ्गमवाणी जीना जीना जीर्णा अयमर्थः भुजो धातुर्वर्तते भुजो आमर्दने अस्मात् धातोः निष्ठा प्रत्यये कृते सति भुज त का स्थिति भुज त तव तु प्रत्यय जीन जीन जीनवान् जीनवत् भवति जीनवान् पुल्लिङ्गे जीनवान् जीनवन्तौ जीनवन्तः अहमपि जीनवान् भविष्यामि इदानीम् अहं युवा अस्मि किन्तु कस्मिंश्चित् दिने अहमपि जीनवान् भविष्यामि एतत् शरीरं जीर्णं भविष्यति न वा निश्चयेन जीर्णं भवत्येव पूर्वं यथा वयं युवानः तथैव अस्माकं पितरः अपि युवानः आसन् न वा इदानीं ते जीनाः जाताः तथैव वयमपि अग्रे जीनाः भविष्यामः इति कालस्य गतिः न कमपि त्यजति सर्वे जीर्णाः भवन्ति अस्य प्रत्यय तु भूतार्थ प्रत्यय भूत तर्हि किं जीन भविष्यामः जीन तत्र किम् अहं तथैव प्रयोगं करोमि किं तत्र भवति नपुंसके भावे क्तः भावे अपि भवति क्तः प्रत्ययः जीनः भविष्यामि इत्युक्ते जीर्णः जीनशब्दस्य अर्थः जीर्णः जीर्णः इत्युक्ते यः पुरातनः जातः इति तु भवत्येव किन्तु जीर्णता इत्यस्य अर्थस्यापि बोधनं करोति निष्ठा प्रत्ययान्तः शब्दः यदा अग्रे अस्मिन् पुटे नास्ति अग्रे आगमिष्यति नपुंसके भावेक्तः
नपुंसकत्व विशिष्ट भावे क्त प्रत्यय भवति हसितं हसितं मधुरं पठितं मधुरं हसितं पठितम् इत्युक्ते हसनं पठनं गमनम् इति अर्थः भवति तस्य भावे अपि भवति भवान् प्रश्नं तु सम्यक् कृतवान् यदि भूतार्थे भवति निष्ठा प्रत्ययः तर्हि भविष्यामि इति कथं तर्हि तत्र जीर्णः भविष्यामि जीर्णता मम शरीरे आगमिष्यति भावे अर्थं स्वीकृत्य तत्र भवति भूतकालता न वर्तते तत्र ओदित यः धातुर्वर्तते यस्य धातोः ओकारस्य इति संज्ञा वर्तते तस्मात् धातोः अपि विहितस्य निष्ठा प्रत्ययस्य स्थाने न आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते ओदितश्च ओदितश्च ओदितः पंचमी विभक्ति एकवचनं च इति अव्ययम् ओत् इत् यस्य ओकारः इत् संज्ञकः वर्तते यस्य धातोः यथा भुजो भुजो धातौ किं वर्तते ओकारः इत् संज्ञकः वर्तते अतः अयं धातु कीदृशः वर्तते ओदित ओदित धातुर्वर्तते अस्मात् धातोः विहितः यः निष्ठा प्रत्ययः तस्यापि स्थाने किं भवति न आदेशः भवति भुज धातुर्वर्तते भुज अग्रे भवति निष्ठा त प्रत्ययः तस्य स्थाने नकारे सति भुज न का स्थितिर्वर्तते भुज भुज न किन्तु यः नकारादेशः अभवत् निष्ठा प्रत्ययस्य स्थाने स केन सूत्रेण अभवत् न आदेश केन सूत्रेण ओदितश्च इति सूत्रेण इति एतत् सूत्रं त्रिपादी वर्तते अष्टमाध्यायस्य द्वितीयपादस्य पञ्चचत्वारिंशत्तम क्रमाङ्कस्य सूत्रमिदं त्रिपादिः वर्तते न वा वर्तते त्रिपादिसूत्रम् असिद्धं वर्तते केषाम् अपेक्षया सिद्धं सपात् सप्ताध्यायीं प्रति असिद्धं तथा च पूर्वं प्रति परं शास्त्रम् असिद्धं त्रिपाद्यामपि पूर्वशास्त्रदृष्ट्या परं शास्त्रम् असिद्धं वर्तते अतः अत्र एकं सूत्रं प्रवर्तते चोः कुः झलि परे सति किं भवति च वर्गस्य स्थाने क वर्गादेशः भवति अत्र यः नकारादेशः तद्विधायकं सूत्रम् असिद्धं वर्तते चोः कुः सूत्रदृष्ट्या चोः कुः सूत्रस्य क्रमाङ्कः वर्तते अष्टमाध्यायस्य द्वितीयपादस्य 30तम क्रमाङ्कस्य तत् सूत्रम् इदं सूत्रं वर्तते 45 क्रमाङ्कस्य अतः एतत् सूत्रं चोः कुः इति सूत्रदृष्ट्या असिद्धं वर्तते तेन चोः कुः सूत्रं यदा अत्र आगच्छति जकारस्य स्थाने कवर्गादेशकरणाय तदा तत् सूत्रम् अत्र नकारं न पश्यति अपि तु तकारमेव पश्यति यतः एतत् सूत्रम् असिद्धं नकार विधायकं सूत्रं चोः कुः सूत्रदृष्ट्या असिद्धं वर्तते अतः अनेन सूत्रेण कृतं कार्यं चोः कुः सूत्रं न मन्यते न स्वीकरोति तस्य दृष्ट्या नास्ति तत् कार्यं तस्य दृष्ट्या तु तत्र तकार एव अतः किं भवति अत्र जकारस्य स्थाने गकारादेशः भवति चोः कुः सूत्रेण गकारादेशे सति भुग्नः इति रूपं चोः कुः सूत्रं न मन्यते तत्र नकारं किन्तु नकारः तु जातः एव तस्य दृष्ट्या नास्ति किन्तु अस्ति एव अतः रूपं भवति भुग्नः भुग्नः यस्य त्रोटनं कृतं तद् भवति भुग्नः टु ओष्वी अपरमेकम् उदाहरणम् उदितश्च सूत्रस्य दीयते टु ओष्वी टु आदि टुडवः सूत्रेण टु इत्यस्य इति संज्ञा भवति ओकारस्य उपदेशे जनुनासिक इति सूत्रेण इति संज्ञा भवति धातु अवशिष्यते श्वी कः धातुः श्वी अस्मात् धातोः निष्ठाक्त प्रत्यय कृते सति श्वी त अत्रापि सम्प्रसारणकरणाय सूत्रमेकं वर्तते वचिस्वपि यजादीनां किति यजादि
धातौ अयमपि धातुर्वर्तते श्वी धातुः Yeah. श्वयतिश्चेति यजिर्वपिर्वहिश्चैव वसिर्वे वे इत्यपि भे वदि श्वयतिश्चेति भे वदि श्वयतिश्चेति यजाद्याः स्युरिमे नव श्वयति तत्र यजादिषु एकः धातुर्वर्तते श्वी यजादिगणपठितात् धातोः कित् प्रत्यये परे सति किं भवति संप्रसारणं श्वी धातोः संप्रसारणं भवति रे संप्रसारणं श्वी तस्य वकारस्य स्थाने संप्रसारणं भवति संप्रसारणे सति वकारस्य स्थाने उकारः भवति शु किम् अभवत् शु तदनन्तरं यः अवशिष्ट इकारः श्वी धातुः तस्य स्थाने पूर्वरूपं भवति संप्रसारणाच्च सूत्रेण शी इति जातं किं शी उपसर्ग वर्तते उद् उद् शीन शु शु इति संप्रसारणम् इकारेण भवति संप्रसारणम् उकारः भवति यतः अत्र वकारस्य स्थाने संप्रसारणं किम् उकारः शु किम् अभवत् शु उद् उपसर्ग वर्तते उद् शु अग्रे निष्ठा त प्रत्ययः तदनन्तरं किं भवति शु यः उकारः वर्तते संप्रसारणस्य तस्य दीर्घकरणाय सूत्रं गतं हलः अङ्गावयवात् हलः परः यत् संप्रसारणं तदन्तस्य अङ्गस्य दीर्घः अनेन सूत्रेण हल इति सूत्रेण शु अत्र दीर्घः भवति शु अग्रे निष्ठा त प्रत्ययस्य स्थाने प्रकृतेन सूत्रेण नकारादेशः भवति ओदितश्च सूत्रेण शून किम् अभवत् शून तदनन्तरम् उपसर्ग वर्तते उद् उद् शून अत्र कः सन्धिर्भवति उद् शून पूर्वं स्तोष्टुनाष्टुः इति सूत्रेण दकारस्य स्थाने जकारः भवति तदनन्तरं खरीच इति सूत्रेण जकारस्य स्थाने चकारः भवति तदनन्तरं षष्ठोष्ठी इति सूत्रेण षकारस्य स्थाने छकारः भवति छकारे सति रूपम् उच्छूनः उच्छूनः इति रूपं सिद्ध्यति उच्छून इत्युक्ते वृद्धिङ्गतः किं स्फोटकं यथा आगच्छति अस्माकं शरीरे फोडा इति उच्छूनः शरीरस्य किं भवति कस्मिंश्चित् स्थाने स्फोटनेन वृद्धिर्भवति उच्छूनता आगतवती भवति न वा रे तव मुखे अद्य उच्छूनता दृश्यते उच्छूनता इत्युक्ते कुलना वृद्धिङ्गतः इति उच्छूनः इत्युक्ते वृद्धिङ्गतः केनचित् कारणेन तत्र शरीरे वृद्धिः जाता वर्तते सा भवति उच्छूनता स्फोटनं भुक्तवान् उच्छूनवान् अग्रे केवलम् उच्छूनवत् उच्छूनवान् भुग्नवान् इति भवति केवलम् एकं सूत्रं वयम् अग्रे पश्यामः सरलानि सन्ति एतानि सूत्राणि वस्तुदृष्ट्या शुष धातोः त प्रत्यये शुष धातोः निष्ठा प्रत्यये कृते सति तस्य स्थाने ककार आदेश विधानाय सूत्रं वर्तते शुषः कः शुषः पंचमी विभक्ते एकवचनं कः इत्यापि पंचमी प्रथमा विभक्ते एकवचनं शुष धातोः विहितः यः निष्ठा प्रत्ययः तो फिर ओढ़ना चाहिए तब तस्य स्थाने किं भवति कः तस्य स्थाने क आदेशः भवति शुष् तकारः आसीत् तस्य निष्ठा त प्रत्ययस्य स्थाने क भवति शुष्क शुष् धातोः निष्ठा प्रत्ययान्तं रूपं किं शुष्क इति भवति शुष्कः शुष्कः इत्युक्ते यत् शुष्क शुष्क इत्युक्ते सुख गया इत्यस्मिन् अर्थे इदं सरः शुष्कं सरोवरं शुष्कं पचो वः गुरु ये फिर तो इस सूत्र में भी तई रहा होगा तभी कहा हुआ इसी सूत्र से क्या शुषा कह तो त सुसतः तः न तत्र त प्रत्ययस्य स्थाने क भवति अच्छा
अन्यथा निष्ठा प्रत्यय सर्वत्र भिन्न भिन्न कर्तव्यः तर्हि निष्ठा प्रत्ययस्य यः तकार वर्तते तस्यैव स्थाने अस्मात् धातोः क आदेशः भवति सर्वत्र क नास्ति केवलं शुष धातोः एव विहितः यः निष्ठा प्रत्ययः तस्य स्थाने क आदेशः इति न कर्तव्यं सर्वेषां धातूनां कृते स्वतन्त्रः स्वतन्त्रः प्रत्ययः यदि निर्मातव्यः चेत् अनेनैव लघुपुस्तकेन वयं किं व्यथिताः चेत् एतावत् सुदीर्घं व्याकरणं भवेत् चेत् सर्वे व्याकरणं परित्यज्य आङ्ग्लभाषामेव पठिष्यन्ति सम्प्रति अपि पठन्ति एव पचो वः पचः पञ्चमी विभक्ते एकवचनं वः इति प्रथमा विभक्ते एकवचनं पच धातोः विहितः यः निष्ठा प्रत्ययः तस्य स्थाने व आदेशः स्यात् पच व इति स्थितिः भवति पच व किन्तु इदं वकारादेशविधायकं सूत्रम् असिद्धं वर्तते चोः कुः सूत्रदृष्ट्या अतः चोः कुः सूत्रम् अत्र चकारस्य स्थाने कवर्गादेश ककारादेशं करोति पक् अग्रे वर्तते वः पक् व सुप्रत्यये कृते सति वः वयं श्रुतवन्तः न वा यदा पतञ्जलमहर्षिः स्वशिष्यान् दग्धीकृतवान् यतः ते भाष्यं पठन्तः आसन् शिष्याः सर्वे पतञ्जलमहर्षिः कस्य अवतारः वर्तते शेषभगवतः अवतारः मध्ये किम् आसीत् तत्र जवनिका आसीत् जवनिका इत्युक्ते पडदा मध्ये आसीत् स्थापितः यथा अहम् अत्र अस्मि तदा भवन्तः शृण्वन्ति किन्तु मध्ये एकं वस्त्रं वर्तते स्म तत्र अन्तः उपविश्य आचार्यः वदन्तः आसन् भाष्यं बहवः छात्राः तत्र आसन् सर्वे छात्राः भिन्नं भिन्नं शृण्वन्ति स्म लेखनं कुर्वन्तः आसन् सर्वे छात्राः आचार्य अहं वदामि भवान् अन्यत् शृणोति अयम् अन्यत् शृणोति आचार्याणां सामर्थ्यं तत् शेषभगवतावतारः सहस्रं मुखानि सन्ति तेषां सहस्राणि अतः कस्यचित् मुखात् किञ्चित् निर्गच्छन् आसीत् कस्यचित् मुखात् किञ्चित् भिन्नं भिन्नं तदा किम् अभवत् आचार्याः उक्तवन्तः यत् एतद् जवनिका वर्तते तस्य अपसारणं मा कुर्वन्तु किन्तु केचन छात्राः उद्दण्डाः भवन्ति एव सर्वत्र एव अतः कश्चन छात्रः शृण्वन् आसन् दृष्टवान् अयं किं लिखति मम सन्निकटः उपविष्टः यः सः किं लिखति दृष्टवान् सः तु अन्यदेव लिखति किन्तु अहं तु अन्यत् शृणोमि इत्थम् अन्यत् कथं लिखति तदा सः इत्थं कृतवान् किं लिखन् अस्ति भवान् इति सः उक्तवान् सङ्केतेनैव तिष्ठ यथा अहं शृणोमि तथैव लिखामि तस्य आश्चर्यं जातं कथम् अहम् अन्यत् शृणोमि अयम् अन्यत् लिखति इत्युक्ते अयम् अन्यत् शृणोति तदनन्तरं सः अन्यः यः छात्रः वर्तते तस्य सन्निकटः द्वितीयः छात्रः तस्यापि टिप्पणीपुस्तिकायां यदा दृष्टवान् तत्रापि सः भिन्नं लिखन् आसीत् तद् दृष्ट्वा तस्य मनसि आश्चर्यं जातं किं वर्तते तत् अतः सः ईषत् पटम् अपसार्य दृष्टवान् तत्र एकः उद्दण्डः छात्रः तेन अपसारणं यदा कृतं तदा आचार्याः उक्तवन्तः मा अपसारयन्तु किन्तु छात्रैः आज्ञा उल्लङ्घनं कृतम् अतः किं जातं तत्र शेषभगवतः स्वरूपे आसन् आचार्याः शेषभगवतः केवलं श्वासेनैव सर्वे दग्धीजाताः आचार्याः भस्मीकृतवन्तः सर्वान् छात्रान् सर्वे छात्राः दग्धाः इदानीम् अग्रे भाष्यस्य प्रचारः कः करिष्यति पूर्वं तु पुस्तकानि नासन् कण्ठस्थीकृत्य एव विद्या प्रचलति स्म पूर्वं यथा लघुकौमुदी वर्तते पुस्तकं न वर्तते स्म कण्ठस्थीकुर्वन्तु मम कण्ठस्थी वर्तते भवन्तः कण्ठस्थीकुर्वन्तु भवान् स्वयमेव लघुसिद्धान्तकौमुदी भवन्तु इति पूर्वं स्थितिरासीत् सर्वे छात्राः दग्धाः तदनन्तरं शास्त्रस्य उपदेशाय कः वर्तते तत्र तस्मिन्नेव समये एकः छात्रः आगतः तेषु पूर्वं सः आसीत् किन्तु लघुशङ्का आगतवती अतः सः ततः गतवान् आचार्याः उक्तवन्तः हे त्वं कुत्र आसि सः उक्तवान् सः दृष्टवान् तत्र सर्वे दग्धी जाताः छात्राः
सः भीतवान्, त्वं कुत्र आसीः? सः उक्तवान्, अहं तु लघुशङ्कार्थं गतवान् आसम्। कं पृष्ट्वा लघुशङ्कार्थं त्वं गतवान्? मां पृष्ट्वा त्वया पाठात् गन्तव्यम् इतस्ततः, किमर्थं त्वं गतवान्? तदा त्वं गच्छ, तं दग्धि न कृतवान्। आचार्यः स्वरूपे आगतवन्तः तस्मिन् काले, अतः अभिशापं दत्तवान्। आज्ञाम् अगृहीत्वा एव त्वं लघुशङ्कार्थं गतवान्, अनेन शिक्षा ग्रहणीया। पाठे आचार्यम् अपृष्ट्वा एव बहिर्गमनम् इति न कर्तव्यं कदापि, पृष्ट्वा एव आज्ञां स्वीकृत्य एव। आज्ञां न स्वीकृतवान्, सः न गृहीतवान्, आचार्यः हृष्टवन्तः, अभिशापं च दत्तवन्तः, त्वं पिशाचो भव, पिशाचो भव इति शापं दत्तवान्। तदा सः प्रार्थनां कृतवान्, भो आचार्यः, यदि अहं पिशाचो भविष्यामि चेत् अस्य भाष्यस्य प्रचारः कथं भविष्यति? भवन्तः तु इदानीम् इतः गमिष्यन्ति, वयमेव सर्वे छात्राः आस्म भवतां, किन्तु इदानीं सर्वे मृताः, अहमेकः, मामपि भवान् शापं दत्तवान्, अस्य प्रचारः कथं? मम पिशाचभवनेन मम ग्लानिर्नास्ति, किन्तु अस्य प्रचारः कथं भविष्यति इति मम वर्तते ग्लानिः। तदा आचार्यः प्रसन्नः जातः, उक्तवन्तश्च, रे त्वं भाष्यस्य ज्ञानं गृहीतवान् असि, यत्किञ्चित् अवशिष्टं तत् मम कृपया सर्वं सम्पूर्णं भविष्यति, तथा च त्वं तु पिशाचो भविष्यसि, किन्तु यस्मै योग्याय अधिकारिणे त्वं व्याकरणं महाभाष्यं पाठयिष्यसि, तदा त्वं पिशाचयोनितः मुक्तः भविष्यसि, तथा च तद्भाष्यस्य अग्रे प्रगतिर्भविष्यति। यदा त्वं कंचन विद्यार्थिनं दृष्ट्वा तं पाठयिष्यसि, तदा किं भवेत्? तव मुक्तिर्भविष्यति, तथा च अस्य यत् प्रचलनं तद् अग्रे गमिष्यति। मया भवान् उपदिष्टः, इदानीम् अहं मृतः, तर्हि किं, का हानिः? भवान् वर्तते न वा? एकेन दीपकेन अपरः दीपकः प्रज्वालितः, प्रथमदीपः नष्टः, तर्हि का हानिः? द्वितीयः दीपकः तु वर्तते एव। त्वं कंचन योग्यम् अधिकारिणं दृष्ट्वा तस्मै विद्यां देहि इति आचार्यः उक्तवन्तः। स पिशाचरूपेण एकस्मिन् वृक्षे निवसति स्म, सः यः छात्रः सः। तथा च वाराणस्याः मार्गे सः वृक्षः आसीत्। वाराणसीतः पठित्वा यः कोऽपि छात्रः आगच्छति स्म, तं सः पिशाचः पृच्छति मार्गे एव, हे बालक, व्याकरणं पठितवान् असि? सः वदति, आम्, अहं तु पठितवान् अस्मि। तर्हि वद, पच धातोः निष्ठायां किं रूपम्? तदा सः बालकः वदति, पक्तः। पच धातुः किं, मुक्तः प्रत्यये कृते पक्तः। तदा सः पिशाच तं मारयति स्म, हे मूर्ख, कथं रूपं वदसि, असाधुरूपं वदसि। चपेटिकां ददाति स्म, वः मारणमपि करोति स्म। बहवः छात्राः आगताः, किन्तु सम्यक् उत्तरं न दत्तवन्तः। तदनन्तरं कश्चन छात्रः आगतः, सः पिशाचः पृष्टवान्, पच धातोः निष्ठायां किं रूपं? पक्वः। कथं पक्वः? सः उक्तवान्, पचो वः इति सूत्रं वर्तते। यदा सः तत् सूत्रम् उक्तवान्, तदा सः पिशाचः सन्तुष्टः अभवत्, उक्तवान्, अयमस्ति योग्यः भाष्यपाठनाय। अतः सः उक्तवान्, त्वम् अत्रैव तिष्ठ, अहं तुभ्यं महाभाष्यस्य ज्ञानं दास्यामि। तदा सः किं कृतवान्, तस्य वृक्षस्य यानि पत्राणि, तेषां पत्राणाम् उपरि एव सः रक्तेन भाष्यं लिखितवान्, यत् तस्य कण्ठस्थी आसीत्। तद् भाष्यं लिखित्वा सः अधः पातयति स्म पत्राणि, सर्वाणि पत्राणि अधः पातयति स्म। सः यः छात्रः, सः सर्वाणि पत्राणि एकत्रीकृतवान्, यावन्ति पत्राणि एकत्रीकृतवान्। तदनन्तरं सः पिशाचयोनितः मुक्तः जातः। सः बालकः तानि पत्राणि गृहीत्वा निर्गतवान् ततः। तत्र मार्गे एव सः एकस्मिन् स्थले बहु क्लान्तः अभवत्। ग्रीष्म ऋतोः समयः, क्लान्तः, तत्र तस्य तृष्णापि जाता। अतः जलपानाय तेन दृष्टं, तत्र सरोवरः वर्तते, तडागः वर्तते, कश्चन वृक्षः अपि आसीत्। तत्र गत्वा सः जलपानं कृतवान्। तस्य वृक्षस्य अधः सः ईषत् उपविष्टवान्।
किन्तु श्रमेण तस्य निद्रा आगतवती। यदा निद्रा आगतवती तस्य तेन सह एव तानि पत्राणि आसन्, कस्मिंश्चित् पटे बद्ध्वा स नीतवान् आसीत्। तस्मिन् स्थले अजः आगतः। अजः इत्युक्ते बकरिया आगतः। तदनन्तरम् अजः किं तत्र दृष्ट्वा सः चर्वणम् आरब्धवन्तः। अजः वा अजः इत्युक्ते पुल्लिङ्गः स्त्रीलिङ्गः उभये तत्र चर्वणम् आरब्धवन्तः। तदा ईषत् कालानन्तरं स जागृतः। स दृष्टवान् किं तदा सर्वे अजः भक्षयन्तः आसन् पत्राणि। तदा सः दण्डं गृहीत्वा सर्वान् पलायितवान् ततः। किन्तु तावत्पर्यन्तम् अजः बहूनि पत्राणि खादितवन्तः। तेन तदनन्तरं यद् भाष्यस्य अध्ययनं जातं तत् कुत्रचित् मध्ये मध्ये समाप्तं। मध्ये मध्ये सूत्राणां व्याख्यानं न लभते। अतः जनाः वदन्ति अजा भक्षितमिदम्। इदं कीदृशं वर्तते? अजा भक्षितं वर्तते इति वदन्ति। तदहं किमर्थम् उक्तवान्? पचोवः इति। कश्चन पिशाचः मार्गे आगमिष्यति चेत् तव कण्ठं गृहीत्वा, रे मूर्खानन्द, ऋषिकेशे पठित्वा आगतवान् असि, पच धातुनिष्ठायां किं रूपं वद। कथं पक्वः? पचोवः इति सूत्रम् इति वक्तव्यं भवेत्। अस्तु, अग्रिमः विचारः अस्माभिः श्वः करिष्यते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।